शङ्कराधिकृतं गजाननस्तोत्रम्। देवाऊचः गजाननाय पूर्णाय साङ्ख्यरूपमयायते विदेहेन च सर्वत्र संस्थिताय नमो नमः। अमेयाय च हेरम्भ परशुधारकाय ते मूषकवाहनायैव विश्वेशाय नमो नमः। अनन्तभिभवायैव परेषां पररूपिणे शिवपुत्राय देवाय गुहाग्रजाय ते नमः। पार्वतीनन्दनायैव देवानां पालकाय ते सर्वेषां पूज्यदेहाय गणेशाय नमो नमः। स्वानन्दवासिने तुभ्यं शिवस्य कुलदेवत विष्णुवाधीनां विशेषेण कुलदेवाय ते नमः। योगाकाराय सर्वेषां योगशान्तिप्रदाय च ब्रह्मेशाय नमस्तुभ्यं ब्रह्मभूतप्रदाय ते सिद्धिबुद्धिपते नाथ सिद्धिबुद्धिप्रदायिने मायिने मायिकेव्यश्च मोहधाय नमो नमः। लम्बोधराय वै तुभ्यं सर्वोधरगताय च अमायिने च मायाया आधाराय नमो नमः। गजः सर्वस्य बीजं यत्तेन चिह्नेन विघ्नप योगिनस्त्वां प्रजानन्ति तदाकारा भवन्ति ते। तेन त्वं गजवक्त्रश्च किं स्तुमस्त्वां गजानन वेदाधयो विकुण्ठाश्च शङ्कराद्यश्च देवपाः शुक्राद्यश्च शेषाद्याः स्तोतुं शक्ता भवन्ति न। तथापि संस्तुतोऽसि त्वं स्फूर्त्या त्वद्दर्शनात्मना। एवम् उक्त्वा प्रणेनमोस्त्वं गजानन शिवाधयः। स तानुवाच प्रयीतात्मा भक्तिभावेन तोषितः। गजानन उवाच भवत्कृतमिदं स्तोत्रं मदीयं सर्वधं भवेत्। पठते शृण्वते चैव ब्रह्मभूतप्रदायकम्। देवाऊचः गजाननाय पूर्णाय साङ्ख्यरूपमयायते विदेहेन च सर्वत्र संस्थिताय नमो नमः। अमेयाय च हेरम्भ परशुधारकाय ते मूषकवाहनायैव विश्वेशाय नमो नमः। अनन्तभिभवायैव परेषां पररूपिणे शिवपुत्राय देवाय गुहाग्रजाय ते नमः। पार्वतीनन्दनायैव देवानां पालकाय ते सर्वेषां पूज्यदेहाय गणेशाय नमो नमः। स्वानन्दवासिने वासिने तुभ्यं शिवस्य कुलदेवत। विष्णुवाधीनां विशेषेण कुलदेवाय ते नमः। योगाकाराय सर्वेषां योगशान्तिप्रदाय च ब्रह्मेशाय नमस्तुभ्यं ब्रह्मभूतप्रदाय ते। सिद्धिबुद्धिपते नाथ सिद्धिबुद्धिप्रदायिने मायिने मायिकेभ्यश्च मोहधाय नमो नमः। लम्बोदराय वै तुभ्यं सर्वोदरगताय च अमायिने च मायाया आधाराय नमो नमः। गजः सर्वस्य बीजं यत्तेन चिह्नेन विघ्नप योगिनस्त्वां प्रजानन्ति तदाकारा भवन्ति ते। तेन त्वं गजवक्त्रश्च किं स्तुमस्त्वां गजानन वेदाधयो विकुण्ठाश्च शङ्कराद्यश्च देवपाः शुक्राद्यश्च शेषाद्याः स्तोतुं शक्ता भवन्ति न। तथापि संस्तुतोऽसि त्वं स्फूर्त्या त्वद्दर्शनात्मना। एवम् उक्त्वा प्रणेनमोस्त्वं गजानन् शिवाधयः। स तानुवाच प्रयीतात्मा भक्तिभावेन तोषितः। गजानन उवाच भवत्कृतमिदं स्तोत्रं मदीयं सर्वधं भवेत्। पठते शृण्वते चैव ब्रह्मभूतप्रदायकम्। देवाऊचः गजाननाय पूरणाय सांख्यरूपमयायते। विदेहेन च सर्वत्र संस्थिताय नमो नमः। अमेयाय च हेरम्भ परशुधारकाय ते। मूषकवाहनायैव विश्वेशाय नमो नमः। अनन्तभिभवायैव परेषां पररूपिणे शिवपुत्राय देवाय गुहाग्रजाय ते नमः। पार्वतीनन्दनायैव देवानां पालकाय ते। सर्वेषां पूज्यदेहाय गणेशाय नमो नमः। स्वानन्दवासिने तुभ्यं शिवस्य कुलदेवत। विष्णुवाधीनां विशेषेण कुलदेवाय ते नमः। योगाकाराय सर्वेषां योगशान्तिप्रदाय च ब्रह्मेशाय नमस्तुभ्यं ब्रह्मभूतप्रदाय ते। सिद्धिबुद्धिपते नाथ सिद्धिबुद्धिप्रदायिने मायिने मायिकेभ्यश्च मोहधाय नमो नमः। लम्बोदराय वै तुभ्यं सर्वोदरगताय च अमायिने च मायाया आधाराय नमो नमः। गजः सर्वस्य बीजं यत्तेन चिह्नेन विघ्नप योगिनस्त्वां यस्त्वां प्रजानन्ति तदाकारा भवन्ति ते। तेन त्वं गजवक्त्रश्च किं स्तुमस्त्वां गजानन। वेधाधयो विकुण्ठाश्च शङ्कराद्यश्च देवपाः। शुक्राद्यश्च शेषाद्याः स्तोतुं शक्ता भवन्ति न। तथापि संस्तुतोऽसि त्वं स्फूर्त्या त्वद्दर्शनात्मना। एवम् उक्त्वा प्रणेनमोस्त्वं गजानन् शिवाधयः। स तानुवाच प्रयीतात्मा भक्तिभावेन तोषितः। गजानन उवाच भवत्कृतमिदं स्तोत्रं मदीयं सर्वधं भवेत्। पठते शृण्वते चैव ब्रह्मभूतप्रदायकम्। देवाऊचः गजाननाय पूरणाय सांख्यरूपमयाय ते। विदेहेन च सर्वत्र संस्थिताय नमो नमः। अमेयाय च हेरम्भ परशुधारकाय ते। मूषकवाहनायैव विश्वेशाय नमो नमः। अनन्तभिभवायैव परेषां पररूपिणे शिवपुत्राय देवाय गुहाग्रजाय ते नमः। पार्वतीनन्दनायैव देवानां पालकाय ते। सर्वेषां पूज्यदेहाय गणेशाय नमो नमः। स्वानन्दवासिने तुभ्यं शिवस्य कुलदेवत। विष्णुवाधीनां विशेषेण कुलदेवाय ते नमः। योगाकाराय सर्वेषां योगशान्तिप्रदाय च ब्रह्मेशाय नमस्तुभ्यं ब्रह्मभूतप्रदाय ते। सिद्धिबुद्धिपते नाथ सिद्धिबुद्धिप्रदायिने मायिने मायिकेव्यश्च मोहधाय नमो नमः। लम्बोधराय वै तुभ्यं सर्वोधरगताय च अमायिने च मायाया आधाराय नमो नमः। गजः सर्वस्य बीजं यत्तेन चिह्नेन विघ्नप। योगिनस्त्वां प्रजानन्ति तदाकारा भवन्ति ते। तेन त्वं गजवक्त्रश्च किं स्तुमस्त्वां गजानन। वेधाधयो विकुण्ठाश्च शङ्कराद्यश्च देवपाः। शुक्राद्यश्च शेषाद्याः स्तोतुं शक्ता भवन्ति न। तथापि संस्तुतोऽसि त्वं स्फूर्त्या त्वद्दर्शनात्मना। एवम् उक्त्वा प्रणेनमोस्त्वं गजानन् शिवाधयः। स तानुवाच प्रयीतात्मा भक्तिभावेन तोषितः। गजानन उवाच भवत्कृतमिदं स्तोत्रं मदीयं सर्वधं भवेत्। पठते शृण्वते चैव ब्रह्मभूतप्रदायकम्। देवाऊचः गजाननाय पूरणाय सांख्यरूपमयायते विदेहेन च सर्वत्र संस्थिताय नमो नमः। अमेयाय च हेरम्भ परशुधारकाय ते मूषकवाहनायैव विश्वेशाय नमो नमः। अनन्तभिभवायैव परेषां पररूपिणे शिवपुत्राय देवाय गुहाग्रजाय ते नमः। पार्वतीनन्दनायैव देवानां पालकाय ते सर्वेषां पूज्यदेहाय गणेशाय नमो नमः। स्वानन्दवासिने तुभ्यं शिवस्य कुलदेवत विष्णुवाधीनां विशेषेण कुलदेवाय ते नमः। योगाकाराय सर्वेषां योगशान्तिप्रदाय च ब्रह्मेशाय नमस्तुभ्यं ब्रह्मभूतप्रदाय ते सिद्धिबुद्धिपते नाथ सिद्धिबुद्धिप्रदायिने मायिने मायिकेव्यश्च मोहधाय नमो नमः। लम्बोधराय वै तुभ्यं सर्वोधरगताय च अमायिने च मायाया आधाराय नमो नमः। गजः सर्वस्य बीजं यत्तेन चिह्नेन विघ्नप योगिनस्त्वां प्रजानन्ति तदाकारा भवन्ति ते। तेन त्वं गजवक्त्रश्च किं स्तुमस्त्वां गजानन वेदाधयो विकुण्ठाश्च शङ्कराद्यश्च देवपाः शुक्राद्यश्च शेषाद्याः स्तोतुं शक्ता भवन्ति न। तथापि संस्तुतोऽसि त्वं स्फूर्त्या त्वद्दर्शनात्मना। एवम् उक्त्वा प्रणेनमोस्त्वं गजानन् शिवाधयः। स तानुवाच प्रयीतात्मा भक्तिभावेन तोषितः। गजानन उवाच भवत्कृतमिदं स्तोत्रं मदीयं सर्वधं भवेत्। पठते शृण्वते चैव ब्रह्मभूतप्रदायकम्।